श्रीगणेशाय नमः। अथ श्री घटिकाचल हनुमत् स्तोत्र। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि। श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच ब्रह्मन् पुरा विवादो भून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः। अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः। घटिकादेवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं। घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः। ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे। तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे। वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरं। पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं। तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजेन्नित्यं सर्वारिष्टविवर्जितः। सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः। तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले। नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति। विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः 12 तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः। निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा। ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः। तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम्। एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च। विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन्
निन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः। श्रीहनुमद्देवार्पणमस्तु। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच ब्रह्मन्पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद् रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजेन्नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले। नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च
विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः। एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः। श्रीहनुमद्देवार्पणमस्तु। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः। ब्रह्मोवाच ब्रह्मन्पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले। नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या
तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे। नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन्पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु। एकमासाद्वरदः साक्षात् द्विमासाद् रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरं पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजेन्नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले। नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं
श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन्पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब
निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं दरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन्पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरं पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजेन्नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा
ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन् पुरा विवादो भून् नारायणकपीसयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरं पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः
निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन् पुरा विवादोऽभून् नारायणकपीसयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरं पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजेन्नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु
नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन्पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद ब्रह्मोवाच
ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः श्रीहनुमद्देवार्पणमस्तु अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूल वासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन् पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद्वरदः साक्षात् द्विमासाद्रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरं पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान् आञ्जनेयः प्रसीदति विधानं तस्य मन्त्रस्य होमं चैव विशेषतः
कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्र प्रसादतः श्रीहनुमद्देवार्पणमस्तु। अतिपाटलवक्त्राब्जं धृतहेमाद्रिविग्रहम् आञ्जनेयं शङ्खचक्र पाणिं चेतसि धीमहि श्रीयोगपीठविन्यस्त व्यत्यस्तचरणाम्बुजं धरार्यभयमुद्राक्ष मालापट्टिकयायुतं पारिजाततरोर्मूलवासिनं वनवासिनं पश्चिमाभिमुखं बालं नृहरिर्ध्यानसंस्थितं सर्वाभीष्टप्रदं नृणां हनुमन्तमुपास्महे नारद उवाच स्थानानामुत्तमं स्थानं किं स्थानं वद मे पितः ब्रह्मोवाच ब्रह्मन् पुरा विवादोऽभून् नारायणकपीशयोः तत्तेऽहं सम्प्रवक्ष्यामि सावधानमनः शृणु एकमासाद् वरदः साक्षात् द्विमासाद् रङ्गनायकः मासार्धेन प्रवक्ष्यामि तथा वै वेङ्कटेश्वरः अर्धमासेन दास्यामि कृतं तु परमं शिवं घटिकाचलसंस्थानात् घटिकाचलवल्लभः हनुमानञ्जनासूनु रामभक्तो जितेन्द्रियः घटिका देवकाम्यानां कामदाता भवाम्यहं शङ्खचक्रप्रदो येन प्रदास्यामि हरेः पदं घटिकाचलसंस्थाने घटिकां वसते यदि स मुक्तः सर्वलोकेषु वायुपुत्रप्रसादतः ब्रह्मतीर्थस्य निकटे राघवेन्द्रस्य सन्निधौ वायुपुत्रं समालोक्य न भयं विद्यते नरे तस्माद्वायुसुतस्थानं पवित्रमतिदुर्लभं पूर्वाब्धे पश्चिमे भागे दक्षिणाब्धेस्तथोत्तरे वेङ्कटाद्दक्षिणे भागे पर्वते घटिकाचले तत्रैव ऋषयः सर्वे तपस्तप्यन्ति सादरम् पञ्चाक्षरमहामन्त्रं द्विषट्कं च द्विजातीनां नाममन्त्रं ततः श्रीमन् स्त्रीशूद्राणामुदाहृतं तत्र स्नात्वा ब्रह्मतीर्थे नत्वा तं वायुमन्दिरे वायुपुत्रं भजे नित्यं सर्वारिष्टविवर्जितः सेवते मण्डलं नित्यं तथा वैहर्धमण्डलं वाञ्छितं विन्दते नित्यं वायुपुत्रप्रसादतः तस्मात् त्वमपि भोः पुत्र निवासं घटिकाचले नारद उवाच कथं वासः प्रकर्तव्यो घटिकाचलमस्तके केन मन्त्रेण बलवान्
आञ्जनेयः प्रसीदति। विधानं तस्य मन्त्रस्य होमं चैव विशेषतः कियत्कालं तत्र वासं कर्तव्यं तन्ममावद। ब्रह्मोवाच ब्रह्मतीर्थे ततः स्नात्वा हनुमत्सम्मुखे स्थितः द्वादशाक्षरमन्त्रं तु नित्यमष्टसहस्रकं जपे नियमतः शुद्धस्तद्भक्तस्तु परायणः निराहारः फलाहारो ब्रह्मचर्यव्रते स्थितः मण्डलं तत्र वस्तव्यं भक्तियुक्तेन चेतसा ध्यानश्लोकं प्रवक्ष्यामि शृणु नारद तत्त्वतः तमञ्जनानन्दनमिन्दुबिम्ब निभाननं सुन्दरमप्रमेयं सीतासुतं सूक्ष्मगुणस्वदेहं श्रीरामपादार्पणचित्तवृत्तिम् एवं ध्यात्वा सदा भक्त्या तत्पादजलजं मुदा चतुर्थांशेन होमं वा कर्तव्यं पायसेन च विधिना विधियुक्तस्तु विदित्वा घटिकाचलं जगाम जयमनविच्छन् इन्द्रियाणां महामनाः एवं नियमयुक्तः सन् यः करोति हरेः प्रियं विजयं विन्दते देहि वायुपुत्रप्रसादतः। श्रीहनुमद्देवार्पणमस्तु।